नमस्काराः। अहं डॉक्टर सुषमा चौधरी। अद्भिः गात्राणि शुध्यन्ति, मनः सत्येन शुध्यते, विद्या तपोभ्यां भूतात्मा बुद्धिर्ज्ञानेन शुध्यते। यथा सुपरिचितम् इदं यत् मानवजीवनस्य मुख्योद्देश्यानि सन्ति धर्मार्थकाममोक्षाः। पुरुषार्थचतुष्टयेनापि विज्ञायन्ते इमानि उद्देश्यानि। येषां प्राप्तये च शरीरस्य इन्द्रियाणां चित्तस्य च शुद्धिः आवश्यकी एव। अतः एतदर्थम् अस्माभिः योगः प्रयत्नीयो भवति। अद्य अन्तर्राष्ट्रीय योग दिवसस्य सुअवसरे अस्माभिः सह उद्बोधयितुम् उपस्थिताः सन्ति प्राच्यविद्या प्रतिष्ठानस्य निदेशकाः, दिल्ली संस्कृत एवं हिंदी अकादम्याः पूर्वसचिवाः डॉक्टर जीतराम भट्ट महोदयाः। महोदयाः, अद्यतनीये कार्यक्रमेऽहं भवतां हार्दिकं स्वागतम् अभिनन्दनं च व्याहरामि। नमो नमः सुषमा महोदया, भवतीनामपि अभिनन्दनम्। महोदयाः, सर्वप्रथमं वयं भवत् माध्यमेन ज्ञातुकामाः यत् योगः किम् अस्ति अथवा योगस्य किं स्वरूपम्? सुषमा महोदया, तत्र योगः युज् इति धातु वर्तते। दिवाति मध्ये तु वर्तते युज् समाधुः, रुधादि गण मध्ये वर्तते रुधिर्योगे, चुरादि मध्ये वर्तते युज् संयमने। तो तर्हि किमस्ति, त्रयाणां तत्र गणानां यत् तत्र युज् धातुः अर्थः वर्तते, तत्र योग विषये अधुना यत् योगः प्रचलति तस्मिन् सन्दर्भे सार्थकः भवति। यथा युज् समाधौ, युज् योगे, युजिर्योगे, युज् संयमने च। अथ च तत्र योगस्य विषये ऋग्वेदेऽपि उक्तं, तत्र पातञ्जलि योग दर्शनेन उक्तं योगश्चित्तवृत्ति निरोधः। तत्र सांख्य दर्शनेन उक्तं पुरुष प्रकृत्योर वियोगोऽपि योग इत्यभिधीयते। विष्णु पुराणे उक्तं योगः संयोगः इत्युक्तः जीवात्म परमात्मनः। भगवद गीतायाम् उक्तं सिद्धा सिद्धयो समो भूत्वा समत्वं योग उच्यते। भगवद गीतायामेव उक्तं तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम्। तु तर्हि विभिन्न शास्त्रेषु विविधः आचार्यः योग विषये बहु तत्र प्रतिपादितं। योगः तु भारतस्य जीवनशैल्यां तत्र जीवनाधारः वर्तते। तो अस्मिन् सन्दर्भे योगः यत् भारतं विश्वगुरुः यत् पूर्वम् आसीत्, तस्मिन् सन्दर्भे योगस्य महत्वपूर्ण भूमिका वर्तते। तो योगः न केवलम् एकं शास्त्रं वर्तते, दर्शनं वर्तते, जीवनशैल्याः तत्र अस्माकं व्यवहारः वर्तते। योगः कर्मसु कौशलं वर्तते, योगः जीवनाधारः वर्तते। अतिशोभनम्। योगस्य दार्शनिकं शारीरिकं च महत्त्वं वयं ज्ञातुमिच्छामः। अतः अत्र भवत् विचाराः के सन्ति? तर्हि यत् योगः अधुना चलति तत्र तु योगः तत्र शारीरिकरूपेण एव चलति, किन्तु अस्माकं भारते विश्वविद्यालयेषु अथवा गुरुकुलेषु, प्राचीनेषु गुरुकुलेषु योगविषयस्य दर्शनरूपेण अपि तत्र अध्ययनं चलति स्म। तत्र साङ्ख्ययोगः अस्माकं योगाधारितः एव वर्तते। दर्शनानि तु योगाधारितानि एव सन्ति, सर्वाणि अपि दर्शनानि। यतः किं वर्तते, यत् अस्माकं यत् जीवनं वर्तते, यथा महर्षि पतञ्जलि उक्तवान् यत् योगश्चित्तवृत्तिनिरोधः तु वर्तते, किन्तु तत्र अष्टाङ्गयोगः वर्तते। अष्टाङ्गयोग, यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधि। तो तर्हि तत्र यथा तत्र यमः वर्तते, तो पञ्च यमाः सन्ति। पञ्च यमेषु वर्तते सत्य, अहिंसा, अस्तेय, अपरिग्रह, ब्रह्मचर्यश्च। तत्र नियमः वर्तते, नियमाः सन्ति पञ्च, शौच, सन्तोष, तपः, स्वाध्यायः, तत्र ईश्वर प्राणिधानं च। तु आसनानि, प्राणायामः, प्रत्याहारः, धारणः, ध्यानः, समाधि सर्वमपि तत्र दर्शनाधारितमेव वर्तते। दर्शनाधारितं यद् ज्ञानं वर्तते तत्तु जीवनाय भवत्येव, किन्तु तेषु यथा आसनानि सन्ति, यथा ध्यानं वर्तते, यथा प्रत्याहारः वर्तते, यम नियमाः अपि सन्ति, तु शरीर विकासाय अपि सन्ति, शरीरस्य स्वस्थाय अपि सन्ति। तत्र आयुर्वेदेपि
योगस्य तत्र प्रावधानं वर्तते, तत्र अध्यात्मे अपि योगस्य प्रावधानं वर्तते। अस्माकं या जीवनपद्धतिः वर्तते, जीवनपद्धतोपि योगस्य प्रावधानं वर्तते। तु तर्हि शरीरविकासाय शरीरस्वास्थ्याय तु योगस्य आवश्यकता वर्तते एव। अस्तु महोदयाः, समाजस्य उन्नत्यै च योगः कथं सहायकः सिद्धः जातः? भवती उक्तवती यत् योगः यथा शारीरिकविकासाय, यथा भवतीनां प्रश्नः आसीत्, यदि चेत् स्वस्थं शरीरं भवति, स्वस्थे शरीरे एव स्वस्थं मस्तिष्कं भवति। यदि चेत् समाजे स्वस्थ मस्तिष्कः भविष्यन्ति, यदि मस्तिष्कशालिनः जनाः भविष्यन्ति, तो समाजस्य विकासः तु भवत्येव। तर्हि न केवलं शरीरं स्वस्थं भवति, यथा मनसः स्वास्थ्यमपि आवश्यकं वर्तते। यथा भवती जानन्ति एव, यथा अधुना अपि प्रायः समाजे द्वन्द्वरूपे अथवा तत्र या घटना भवन्ति, यदि चेत् जनाः योगं कुर्वन्तु, तो तर्हि तेषां मनसः शान्तिः भविष्यति, मनसु समत्वं योग उच्यते। तो समत्वम् आगमिष्यति। यत्र समत्वं भवति तत्र न काचित् प्रतिपत्तिः भवति, न कोऽपि दोषः भवति, न तत्र युद्धं भवति, न तत्र ईर्ष्या भवति, न तत्र द्वेषं भवति। तो तत्र समाजविकासाय तु वर्तते एव। तत्र योगस्य किम् अस्ति, योगः तु तत्र व्यापकः वर्तते। यथा योगस्य स्वरूपेषु शास्त्रे सूक्तं यथा मन्त्रयोगः वर्तते। तो मन्त्रयोगः वर्तते, यः जनः मन्त्रोच्चारणं करिष्यति सः वृथालापं न करिष्यति। यः जनः मन्त्रेण सह सम्पृक्तः भविष्यति, सः कस्यचित् केन सह तत्र कस्यापि तत्र वार्ताः दुष्वार्ता न करिष्यति, तर्हि युद्धं न भविष्यति। अथ च तत्र वर्तते यथा हठ योगः वर्तते, लय योगः वर्तते, राजयोगः वर्तते। तु तर्हि एतेषु योगेषु समाजस्य तत्र संरचनाय, एकतायै, साहचर्याय तु बहु वर्णनं वर्तते। अथ च किमस्ति, गीतायां तत्र भगवता कृष्णेन भक्तियोगः तत्र उक्तमेव। यदि चेत् भक्तियोगः भवति, तो भक्तो एव श्रद्धा वर्तते। यदि चेत् जनस्य मनसि भक्ति भविष्यति, तो सः स्वकीयाय पित्रे अथ च मातुः कृते, गुरुजनाय, तस्य मनसि श्रद्धा भविष्यति। यत्र श्रद्धा भवति तत्र न कापि समस्या भवति। तु अथ च कृष्णेन उक्तं कर्मयोगः। यदि चेत् जनः कर्म करिष्यति, तत्र कर्माणि करिष्यति, तो तत्र कापि समस्या वर्तते, न आजीविका समस्या भविष्यति, तस्य पार्श्वे समयस्य न्यूनता भविष्यति, सः तत्र प्रवृत्तः भविष्यति, तत्र कार्येषु लग्नः भविष्यति, तत्र धनार्जनमपि भविष्यति। यत्र धनार्जनं भविष्यति तत्र न कापि समस्या वर्तते। तु एवं प्रकारेण तु योगः तत्र समाजस्य कृते बहु उपयोगी वर्तते। कृष्णेन तु गीतायां, तत्र गीता तु तत्र दर्शनं वर्तते, जीवनदर्शनं वर्तते। गीता तु दर्शनस्य, योगदर्शनस्य एव तत्र ग्रन्थः वर्तते। तु कर्मयोगः, भक्तियोगः तु वर्तते, तत्र ज्ञानयोगः अपि वर्तते गीतायां। यदा जनः ज्ञानयोगे प्रवृत्तः भविष्यति, तु यदा ज्ञानहीनः जनः, अज्ञानी जनः तत्र कलहमेव करोति। तु यदि जनः ज्ञानी भविष्यति, तो तर्हि समाजे यत्र तत्र कुत्रापि तत्र वयं पश्यामः, यत्र ये अज्ञानिजनानां तत्र साहचर्यं भवति, तत्र युद्धम् अपि भवति, तत्र कुतर्काणि अपि भवन्ति, तत्र जनाः साहचर्येण न निवसन्ति, कलहं कृत्वा परस्परं तत्र लघु लघु वार्तासु तत्र परस्परं कलहं कुर्वन्ति। तु ज्ञानयोगः अपि तत्र आवश्यकं वर्तते। तु तर्हि गीतायां उक्त विषये सह यदि योगस्य प्रतिपादनं भवेत्, योगस्य प्रसारः भवेत्, तो तर्हि समाजे साहचर्यम्, एकता, परस्परं प्रेमः, न केन सह अपि युद्धं, न कापि तत्र समस्या न भविष्यति।
बहु उत्तमं, समीचीनमेव। वैश्विकस्तरे योगस्य प्रचारे प्रसारे च भारतस्य विशिष्टा भूमिका अस्ति। अस्मिन् विषये भवद्विचाराः के सन्ति? यथा मया पूर्वम् उक्तं यत् पूर्वं विश्वस्मिन् विश्वे यदि चेत् भारतं विश्वगुरु आसीत् तु तर्हि तत्र योगस्य अपि महत्वपूर्णा भूमिका आसीत्। तु अधुना अपि वयं पश्यामः विश्वस्मिन् विश्वे भारतस्य तत्र यत् पूर्वं स्वरूपम् आसीत्, प्राचीनं स्वरूपम् आसीत्, तस्य प्रत्यावर्तनं भवति, स पुनरागच्छति। तु तस्मिन् सन्दर्भे योगस्य अपि तत्र महती भूमिका वर्तते। यतः तत्र यदा प्रभृति योगस्य तत्र दिवसः विश्वस्य पटले तत्र योगस्य दिवसः तत्र सम्प्रवृत्तः तत्र 21 जून् मासस्य 21 दिनाङ्कः। तु तदा प्रवृत्ति विश्वस्मिन् समस्ते संसारे योगस्य प्रसारः जातः। तत्र किम् अस्ति यत्र संसारे योगस्य प्रसारः तु जातः, किन्तु योगः किं भवति तु तस्य जिज्ञासा, सा जिज्ञासा तु भारतमेव तत्र तस्य निराकरणं करिष्यति। तु भारतस्य तु महत्वपूर्ण भूमिका वर्तते, यतः योगस्य तु प्रादुर्भावः भारतभूमौ एव अभवत्। संस्कृते तु तस्य प्रथमं तत्र कल्पना जाता। संस्कृते सर्वं शास्त्रमेव योगस्य वर्तते। विना संस्कृतेन तु योगस्य परिकल्पना अपि न कर्तुं वयं शक्नुमः। तु संस्कृतं विना योगस्य परिकल्पना नास्ति, भारतं विना योगस्य प्रसारः न भवितुं शक्नोति। तर्हि तत्र आहत्य योगं यदि वयं विश्वस्मिन् विश्वे योगं प्रसारितुम् उत्सुकाः स्मः, तर्हि संस्कृतस्य आशयः तत्र भारतदेशस्य ये योगाचार्याः सन्ति तेषां तत्र मार्गदर्शनम् आवश्यकं वर्तते। अधुना वार्ता सम्पूर्तिकाले भवतां श्रोतॄणां कृते के सन्देशाः सन्ति? अवश्यं। यतः तत्र पतञ्जलि महायोगिनः यत्र योगस्य तत्र यथा पूर्वं कल्पना कृता, न केवलं योगस्य कृतं, तत्र व्याकरणस्य अपि तत्र कृतं, आयुर्वेदस्य अपि कृतं। तर्हि पूर्वं तु अहं पतञ्जलिं तत्र नत्वा मम कविता वर्तते, तम् अहं श्रावयामि जनानां कृते। योगस्य सन्दर्भे कविता वर्तते, संस्कृते अपि वर्तते। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। पतञ्जलिं नत्वा अधुना अहं स्वकीयां कवितां श्रावयामि। योगेन भवति चित्तस्य शुद्धिः, स्वस्थे शरीरे स्वस्थेव बुद्धिः। नित्यं य कुरुते योगासनानि शक्नोति कर्तुं सह दुष्कराणि। योगेन भवति चित्तस्य शुद्धिः, स्वस्थं शरीरे स्वस्थेव बुद्धिः। कुरुते ध्यानं प्रायश्च सायं शक्नोति स्मर्तुं स सर्वशास्त्रम्। योगं य कुरुते वृणुते तं सिद्धि शक्नोति ज्ञातुं सहंसवद्धि। योगेन सत्त्वं सत्त्वेन शान्तिः, योगेन नश्यति चित्तस्य भ्रान्तिः। योगेन विद्या योगेन यमृतं, योगेन मिलति मनसाभिलषितं। योगेन भवति चित्तस्य शुद्धि, स्वस्थे शरीरे स्वस्थेव बुद्धि। अतः मम सन्देशः वर्तते, सर्वे मिलित्वा योगस्य आचरणं कुर्वन्तु। तत्र जीवने न केवलं शारीरिकरूपेण अथवा मनसा आत्मशुद्धे, जीवनशुद्धे, समाजशुद्धे, स्वजीवनस्य परिष्काराय योगस्य आचरणं कुर्वन्तु इति मदीयः सन्देशः वर्तते। भूरिशः धन्यवादाः महोदयाः। सर्वेषामपि अन्तर्राष्ट्रीय योगदिवसस्य शुभकामनाः।